श्री गजानन स्तोत्र श्री गणेशाय नमः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायेव वत्सलासूनवे नमः व्यास भ्रात्रेषु कश्येव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायेव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्यु संहीनो महाश्चर्यं कृतं विभो हते दैत्येधुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते संप्राप्ता विगतज्वरा कर्णौ संपीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः श्रीगणेशाय नमः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायेव वत्सलासूनवे नमः व्यासभ्रात्रेषु कश्येव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायेव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्यु संहीनो महाश्चर्यं कृतं विभो हते दैत्येधुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते संप्राप्ता विगतज्वरा कर्णौ संपीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा
मनु यः स्वस्थलं ययुः। श्री गणेशाय नमः। देवर्षय ऊचुः। नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रेषु कस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः। मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः। तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। श्रीगणेशाय नमः। देवर्षय ऊचुः। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रेषु कस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः। मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः। तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः।
श्री गणेशाय नमः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रेषु कस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादि संयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। श्रीगणेशाय नमः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रेषु कस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। श्रीगणेशाय नमः।
देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायेव वत्सलासूनवे नमः व्यास भ्रात्रे सुकश्येव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वैतुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायेव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः श्रीगणेशाय नमः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायेव वत्सलासूनवे नमः व्यासभ्रात्रे सुकश्येव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वैतुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायेव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः श्रीगणेशाय नमः देवर्षय ऊचुः
नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायेव वत्सलासूनवे नमः व्यास भ्रात्रेषु कश्येव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वैतुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायेव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः श्रीगणेशाय नमः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायेव वत्सलासूनवे नमः व्यासभ्रात्रेषु कश्येव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वैतुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायेव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः श्रीगणेशाय नमः देवर्षय ऊचुः नमस्ते गजवक्त्राय
गजानन स्वरूपिणी पराशर सुतायेव वत्सलासूनवे नमः व्यास भ्रात्रेषु कश्येव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वैतुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायेव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तुष्णीभावं ते सम्प्राप्ता विगतज्वरा कर्णौ सम्पीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्तः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः।